सौन्दर्यलहरी 51 श्लोकम्। शिवे शृङ्गाराद्राततितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हरागिप्यो बीता सरसिरुगसौभाग्यजननी सखेषुष्मेराते मयि जननि दृष्टिं सकरुणा कदे कर्णाप्यर्णं करुत इव पक्ष्मानि ततति पुराम्बेतु चित्त रसमरसविद्रावणफले इमे नेत्रे गोत्रादरपदि कुलोदंशकलिके तव आकरुणाकृष्ट स्मरचरविलासं कलयतग विभक्तत्रैवर्ण्यं यतिकरितलीला जनतया विपादि त्वन्नेत्र धृतयमितं ईशा न दयिते पुनः स्रष्टुं देवान् त्रिगिणहरिरुद्रान् उपरदान् रजसत्वं बिभ्रतमयति गुणानां त्रयमिव पवित्रीकर्तुं नग पशुपतिपराधीनकृतये दयामित्रैनेत्रै अरुणतबलश्यामरुचिभिः न दक्षोणो गङ्गा तपनदनयेति त्रिभवमुं त्रयाणां तीर्थानाम् उपनयसि सम्वेतमनकम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुगुषन्तो धरणितरराजन्यदनये त्वदुन्मेषा जातं जगति तमशेषं प्रलयतग परित्रातुं शङ्गे परिकृतनिमेषास्तव श्रुतग तव भर्णे कर्णे जपनयनमैशुन्यशकिता निलीयन्ते तो ये नियतमनिमेषा सफरिकाः इयं च श्रीभट्ट चदपुडकवाडं कुवलयं जगादि प्रत्यूषे निचिच वैकडय्य प्रविशति तृषाद्राकीयशाधरदलितनीलोद्भलरुचा दवीयां संदीनं स्नभय कृपया मामभिशिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्ये वा समकरनिबातो किमकरग अरालं ते पालीयुकलं मकराजन्यतनये न केशामादत्ते कुसुमचरकोदण्डकुदुकं तिरचीनो यत्र श्रवणपदमुल्लङ्घ्य विलशे अभाङ्गव्याशङ्को दिशति चरचन्दानदिशना स्फुरत्कण्ठभोग प्रतिफलितताडङ्गयुगलं चतुचक्रं मन्ये तव मुखमिदं मन्मथरतो यमारुह्य तृक्य अतियवनिरतं अर्घ्येन्दुचरणं महावीरो मारग प्रमदपतये
सज्जितवते शरस्वत्याशुक्तिः अमृतलकरी कौशलकरीः पिबन्त्या सर्वाणि श्रवणशुलुकाभ्यामविरलौ समत्कारश्लाका चलितशिरश कुण्डलगनो जनत्कारैस्तारे प्रतिवचनमाचष्ट इव ते। ओम श्री मात्रे नमः। कामाक्षी माता की जय।